श्रीकृष्णाय परब्रह्मणे नमः। श्रीमन्नारायणीयं दशकं 84। क्वचिदततपनोपरागकाले पुरिनिदधत्कृतवर्मकामसूनु यदुकुलमहिलावृतः सुतीर्थं समुपगतोऽसि समन्तपञ्चकाख्यम्। बहुतरजनताहिताय तत्र त्वमपि पुनन्विनिमज्य तीर्थतोऽयम् द्विजगणपरिमुक्तवित्तराशिः सममिलतः कुरु पाण्डवादिमित्रैः। तव खलु दयिता जनैः समेता द्रुपदसुता त्वयि गाढभक्तिभारा तदुदितभवदाहृतिप्रकारैः अतिमुमुदे सममन्यभामिनीभिः। तदनु च भगवन्निरीक्ष्य गोपान् अतिकुतुकात् उपगम्य मानयित्वा चिरतरविरहातुराङ्गरेखाः पशुपवधूः सरसं त्वमन्वयासीः। सपदि च भवदीक्षणोत्सवेन प्रमुषितमानहृदां नितम्बिनीनाम् अतिरसपरिमुक्तकञ्चुलीके परिचयहृद्यतरे कुचे न्यलैषीः। रिपुजनकलहैः पुनः पुनर्मे समुपगतैरियति विलम्बनाभूत् इति कृतपरिरम्भने त्वयि द्राक् अतिविवशा खलु राधिका निलिल्ये। अपगतविरहव्यतास्तदाता रहसि विधाय ददात तत्त्वबोधम् परमसुखचिदात्मकोऽहमात्मा इति उदयतु वस्फुटमेव चेतसीति। सुखरसपरिमिश्रितो वियोगः किमपि पुरा भवदुद्धवोपदेशैः समभवदमुतः परन्तु तासां परमसुखैक्यमयी भवद्विचिन्ता। मुनिवरनिवहैस्तवाथ पित्रा दुरितशमाय शुभानि पृच्छ्यमाणैः त्वयि सति किमिदं शुभान्तरैः इति उर्हसितैरपि याचितस्तदासौ। सुमहति यजने वितायमाने प्रमुदितमित्रजने सहैव गोपाः यदुजनमहितास्त्रिमासमात्रं भवदनुशङ्करसं पुरेव भेजुः। व्यपगमसमये समेत्य राधां दृढमुपगुह्य निरीक्ष्य वीतखेदां प्रमुदितहृदयः पुरं प्रयातः पवनपुरेश्वर पाहि मां गदेभ्यः। श्रीकृष्णाय परब्रह्मणे नमः।